न शृण्वेत श्रीश्वराय नमः ॐ प्रणो देवे सरस्वदेवाय ब्रह्माजिवी हे नाम विद्रवतो आ नो दिवो पर्वता सरस्वते

को वै पर्जन्यस्यायतनम् आयतनवान् भवति य एवम् वेद यो पायतनम् वेद आयतनवान् भवतिसरो वायतनम् आयतनवान् भवतिसरस्यायतनम् वेद आयतनवान् भवति

इस कमलों का तो ओ देवा यह नमः हरिया आप यह अनंतराया यह सर्वस्तो मौके आत्रोक का महाकर्म भक्ति कर बसिया यह सर्वस्तिति यह सर्वनिष्ठा ना आप न तिसरून जरती ओ देवता दूसर को निर्यत नो न्याय बध्यम शोत्रो मि शोत्रुजा शिविष्ट पो अलते श्याम ब्रह्म प्राप्त नो महा ओम शांति